अथ सुन्दरकाण्डं रामाय शाश्वतसुविस्तृतषड्गुणाय सर्वेश्वराय बलवीर्यमहार्णवाय नत्वा लिलङ्घैशुरर्णवमुत्पपात निष्पीड्य तं गिरिवरं पवनस्य सूनुः चुक्षोभवारिधिरनुप्रयौच शीघ्रं यादो गणैः सह तदीयबलाभिकृष्टः वृक्षाष्टपर्वतगताः पवनेन पूर्वं क्षिप्तोर्णवे गिरिरुदागमदस्य हेतोः शालोहरस्य गिरिपक्षविनाशकाले क्षिप्तोर्णवे स मरुतोर्वरितात्मपक्षः हैमो गिरिः पवनजस्य तु विश्रमार्थम् उद्भिद्य वारिधिमवर्धनेकसानुः नैवात्र मिश्रमणमैच्छद विश्रमोऽसौ निस्सीमपौरुषबलस्य कुतः श्रमोऽस्य आश्लिष्य पर्वतवरं स ददर्श गच्छन् देवैस्तु नागजननीं प्रहितां वरेण जिज्ञासुभिर्निर्जबलं तव भक्षमेतु यद्यत्त्वमिच्छसि तदित्यमरोदितायाः आस्यं प्रविश्य सपदि प्रविनिः सहितोऽस्मात् देवाननन्दयदुत स्व्रतमेषु रक्षन् दृष्ट्वा सुरप्रणीतां बलमस्य चोग्रं देवाः प्रतुष्टौ मुं सुमनोभिवृष्ट्या तैराधृतः पुनरसौ वियतैव गच्छन् छायाग्रहं तदर्श च सिंहिकाख्यं लङ्कावनाय सकलस्य च निग्रहेस्याः सामर्थ्यमप्रतिहतं प्रददौ विधाता छायामवाक्षिपदसौ पवनात्मजस्य सोऽस्याः शरीरमनुविश्य बिभेद चाशु निस्सीममात्मबलमित्यनुदर्शयानो हत्वैव तामपि विधात्रवराभिगुप्तां लम्भे स लम्भशिखरे निपपातलङ्का प्राकाररूपकगिरावतसञ्चुकोच भूत्वा बिडालसमितो निशितां पुरीं च प्राप्स्यन्द्रदर्शनिजरूपवतीं स लङ्कां रुद्धो नयाश्वथ विजित्य च तां स्वमुष्टिं पिष्टां तयानुमत एव विवेश लङ्कां मार्गमाणो बहिश्चान्तः सुशोषोकवनिकातले ददर्श शिंशुपावृक्षमूलस्थितरमाकृतिम् नरलोकविडम्बस्य जानन् रामस्य हृद्गततं तस्य चेष्टानुसारेण कृत्वा चेष्टाश्च संविदं ताद्रकृष्ट्वा समेताय अङ्गुलीयमदात्ततः सीताया यानि चैवासन्नाकृते स्थानि सर्वशः भूषणानि द्विधा भूत्वा तानैवासंस्तथैव च अथ चूडामणिं दिव्यं दातुं रामाय सा ददौ तेषां विडम्बनायैव दैत्यानां वञ्चनाय च पश्यतां कलिमुख्यानां विडम्बोऽयं कृतो भवेत् कृत्वा कार्यमिदं सर्वं विशङ्कः पवनात्मजः आत्मविष्करणे चित्तं चक्रे मतिमतां वरः अथवनमखिलं तद्रावणास्यावलम्प्य क्षितिरुहमिममेकं वर्जयित्वा शुवीरः रजनिचरविनाशं काङ्क्षमाणोऽतिवेलं मुहुरतिरवनादितोरणं चारुरोह अथाशृणोद्दशाननकपीन्द्रचेष्टितं परं दिदेश किङ्करान् बहून् कपिर्निगृह्यतामिति समस्तशो विमृत्यो वराद्धरस्य किङ्कराः समासदन्महाबलं सुरान्धरात्मनो गजम् अशीतिकोटियूथपं पुरस्य राष्ट्रकायुतम् अनेकहेतिसङ्कुलं कपीन्द्रमावृणोद्भलं समावृतस्तथायुधैः सताडितश्च तैर्भृशं चकारतान् समस्तशस्त्रलप्रहारचूर्णितान् पुनश्च मन्त्रिपुत्रकान् स रावणप्रचोदितान् ममर्दसप्तपर्वतप्रभानवराभिरक्षितान् बलाग्रगामिनस्तथा स शर्ववाक्सु गर्वितान् निहत्य सर्वरक्षसां तृतीयभागमक्षिणोत् अनौपमं हरेर्बलं निशम्य राक्षसाधिपः कुमारमक्षमात्मनः समं सुतं न्ययोजयत स सर्वलोकसाक्षिणः सुतं शरैर्ववर्षः शितैर्वरास्त्रमन्त्रितैर्न चैनमभ्यचालयत समण्डमध्यगासुतं समीक्ष रावणोपमं तृतीय एष चांशुको बलस्य हिते चिन्तयत निधार्य एव रावणः स राघवाय नान्यथा यदीन्द्रजिन्मया हतो न चास्य शक्तिरीक्ष्यते अतस्थयो समो मया तृतीय एष हन्यते विचार्य चैव माशुतं पदो प्रगृह्य पुप्लुवे स चक्रवद्भ्रमातुरं
विधाय रावणात्मजम् अपोथ युद्धरातले क्षणेन मारुतितनुः विचूर्णिते धरातले निजे सुते स रावणः निशम्य शोकतापितस्थ अग्रजं समादिशत् अथेन्द्रजिन्महाशरैर्वरास्त्रसम्प्रयोजितैः ततक्ष वानरोत्तमं न चाशकद्विचालने अतास्त्रमुत्तमं विजयुर्योज सर्वधुस्सहं सतेन ताडितो हरिर्वचिन्तयन्निराकुलः मया वरा विलङ्घिता हैनेकशः स्वयंभुवः समाननीय एव मे ततोऽत्र मानयाम्यहम् इमे च कुर्युरत्र किं प्रहृष्टरक्षसां गणाः इतिह लक्ष्यमेव मे स रावणश्च दृश्यते इदं समीक्ष्य बद्धवस्थितं कपीन्द्रमांशुते बभुन्धरन्यपाशकैर्जगाम चास्त्रमस्य तत् अथ प्रगृह्य तं कपिं समीपमानयंशते निशाचरेश्वरस्य तं स पृष्ठवांश्च रावणः कपे कुतोऽसि कस्य वा किमर्थमीदृशं कृतम् इतीरितः स चावदत् प्रणम्य राममीश्वरम् अवह्यधूतमागतं दुरन्तविक्रमस्य मां रघोत्तमस्य मारुतिं कुलक्षये तवेश्वरं न चेत् प्रदास्यसि त्वरं रघोत्तमप्रियां तदा स्वपुत्रमित्रबान्धवो विनाशमाशु यास्यसि न रामबाणधारणे क्षमाः सुरेश्वरा अपि विरिञ्चि सर्वपूर्वकाः किमु त्वमल्पसारकः प्रकोपितस्य तस्य कः पुरौ स्थितौ क्षमो भवेत् सुरासुरोरगादिके जगत्य चिन्त्यकर्मणः इतीरिते वधोत्यतं नैवारयद्विभीषणः स पुच्छदाह कर्मणि न्ययोज यन्निशाचरान् अथास्य वस्त्रसञ्चयै पिधाय पुच्छमग्नये ददुर्ददाहनास्य तन्हृत्सखो हुताशनः ममर्ष सर्वचेष्टितं स रक्षसां निरामयः बलोद्धतश्च कौतुकात् प्रदुग्धमेव तां पुरीं ददाह चाखिलां पुरीं स्वपुच्छगेन वह्निना कृतिस्थु विश्वकर्मणोऽप्यदह्यतास्य तेजसा सुवर्णरत्नकारितां स राक्षसोत्तमैः सह प्रदह्य सर्वतः पुरीं मुदान्वितो जगर्ज च स रावणं सपुत्रकं तृणोपमं विधाय च तयोः प्रपश्यतो पुरीं विधाय भस्मसाद्ययौ विलङ्घ्य चार्णवं पुनः स्वजातिभिः प्रपोजितः प्रभक्ष्य वानरेषु दुर्मधुप्रभुं समेयिवान् मम सुरेश्वरमगण्यगुणाभिरामं सम्प्राप्य सर्वकपिवीरवरैः समेतः चूडामणिं पवनझत्पदयोर्निधाय सर्वाङ्गकैः प्रणतिमस्य चकार भक्त्या सम्प्राप्य सर्वकपिवीरवरैः समेत चूडामणिं पवनझत्पदयोर्निधाय सर्वाङ्गकैः प्रणतिमस्य चकार भक्त्या रामोऽपि नान्यदनुदातु मुमुष्य योग्यम् अत्यन्तभक्तिभरितस्य विलक्ष्य किञ्चित् स्वात्मप्रधानमधिकं पवनात्मजस्य कुर्वन् समाश्लिषद मुं परमाभितुष्टः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचित श्रीमन्महाभारततात्पर्यनिर्णय 7मोऽध्यायः।